अधुना विवयम् सर्वे वीरयूथवयूथवादि कृष्णपादिवो दिव्यरधुना काल आत्मानुसारिभि तदा वयम् विजेष्यामो यदा दक्षिण एवम् प्रबोधितो मित्रैश्चैद्योगासानुगत्पुरम् हरशेषा पुनस्ते युत्स्वम् दुण पुनम् नृपा

तपो विभाद वत्तु त्याज्ज्यमान निर्विषां सया कृष्णो मध्यत्र विलकृद्धा पदं गतिवभावं तस्य जावद वद्धं गंधिरशष्टम नदेशु हि क्षुद्रसीमाददेव ऋक्मन ऋक्विनं भन्दोज्यदा दृष्ट्वा महात्मो उपयोगं युक्तिलीवयविकरा पतित्वापादयो भक्तो माजं करुणं सवी

ब्रह्माविभागरं कन्याक्रियं कोरवरसदा राज्यस्य भूमेः वित्तस्य च यो मानस्य देदसा मानिवान्यस्य वागेतो श्रीमदानतः शिवन्दिभिः तत्रयं विषमाबुद्धिः सर्वभूतेषु दुर्दुर्भा यनन्त्यस्य सदा वत्तमं सूदां भद्रमत्तमम् आत्मनो घोणेनावेशाद्द्र देवे महायया

Gracias.

कृष्णं <laughs> पति <laughs>

श्रीकृष्णभगवानिति गोविन्दनामसङ्कीर्तनम् गोविन्दनामसंकीर्तनं गोविन्दोविन्दैरथे तन्नोडे भक्त्या भारता श्रीकृष्णन्